భగవద్బాంధవులకు శుభోదయం. ఈ రోజు నుండి మనము శ్రీమద్ రామాయణం శ్లోకము రూపంలో వినబడుచున్నాం. ఈ శ్లోకములు ఏ ఇంటిలో అయితే వినబడతాయో ఆ ఇంటికి ఆపదలు ఆటంకాలు రాకుండా ఆ శ్రీరామచంద్ర ప్రభు రక్షిస్తాడు అని నమ్ముదాం. అలానే ఈ శ్లోకములు మీ ఇంట రోజు రావాలి అంటే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ధన్యవాదములు. शुक्लाम्बरधरम् विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्नोपशान्तये। श्रीमद्वाल्मीकीय रामायणे बालकाण्डम् अथ प्रथमः सर्गः। तपस्वाध्यायनिरतम् तपस्वी वाग्विदाम्बरम् नारदम् परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवम्। कोऽन्वस्मिन् साम्प्रतम् लोके गुणवान् कश्च वीर्यवान् धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यो दृढव्रतः चारित्रेण च को युक्तः सर्वभूतेषु को हितः विद्वान् कः कः समर्थश्च कश्चैकप्रियदर्शनः आत्मवान् को जितक्रोधो द्युतिमान् को न सूयकः कस्य बिभ्यति देवाश्च जातरोषस्य संयुगे एतदिच्छाम्यहम् श्रोतुम् परम् कौतूहलम् हि मे महर्षे त्वम् समर्थोऽसि ज्ञातुमेवम् विधम् नरम् श्रुत्वा चैतत्रिलोकज्ञो वाल्मीकिर्नारदो वचः श्रूयतामिति चामन्त्र्य प्रहृष्टो वाक्यमब्रवीत् बहवो दुर्लभाश्चैव ये त्वया कीर्तिता गुणाः मुने वक्ष्याम्यहम् बुद्ध्वा तैर्युक्तः श्रूयताम् नरः इक्ष्वाकुवंशप्रभवो रामो नाम जनैः श्रुतः नियतात्मा महावीर्यो द्युतिमान् धृतिमान् वशी बुद्धिमान् नीतिमान् वाग्मी श्रीमान् शत्रुनिबर्हणः विपुलांसो महाबाहुः कम्बुग्रीवो महाहनुः महोरस्को महेश्वासो गूढजत्रुररिन्दमः आजानुबाहुः सुशिराः सुललाटः सुविक्रमः समः समविभक्ताङ्गस्निग्धवर्णः प्रतापवान् पीनवक्षा विशालाक्षो लक्ष्मीवान् शुभलक्षणः धर्मज्ञः सत्यसन्धश्च प्रजानाम् च हिते रतः यशस्वी ज्ञानसम्पन्नः शुचिर्वश्यः समाधिमान् प्रजापति समः श्रीमान् धाता रिपुनिषूदनः रक्षिता जीवलोकस्य धर्मस्य परिरक्षिता रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता वेदवेदाङ्गतत्त्वज्ञो धनुर्वेदे च निष्ठितः सर्वशास्त्रार्थतत्त्वज्ञः स्मृतिमान् प्रतिभानवान् सर्वलोकप्रियः साधुरदीनात्मा विचक्षणः सर्वदाभिगतः सद्भिः समुद्र इव सिन्धुभिः आर्यः सर्वसमश्चैव सदैव प्रियदर्शनः स च सर्वगुणोपेतः कौसल्यानन्दवर्धनः समुद्र इव गाम्भीर्ये धैर्येण हिमवानिव विष्णुना सदृशो वीर्ये सोमवत्प्रियदर्शनः कालाग्निसदृशः क्रोधे क्षमया पृथिवी समः धनदेन समस्त्यागे सत्ये धर्म इवापरः तमेवम् गुणसम्पन्नम् रामम् सत्यपराक्रमम् ज्येष्ठम् ज्येष्ठगुणैर्युक्तम् प्रियम् दशरथः सुतम् प्रकृतीनाम् हितैर्युक्तम् प्रकृतिप्रियकाम्यया यौवराज्येन संयोक्तमैच्छत्प्रीत्या महीपतिः तस्याभिषेकसम्भारान् दृष्ट्वा भार्याथ कैकेयी पूर्वम् दत्तवरा देवी वरमेन मयाचत विवासनम् च रामस्य भरतस्याभिषेचनम् स सत्यवचनाद् राजा धर्मपाशेन संयतः विवासयामास सुतम् रामम् दशरथः प्रियम् स जगामवनम् वीरः प्रतिज्ञामनुपालयन् पितुर्वचननिर्देशात् कैकेय्याः प्रियकारणात् तम् व्रजन्तम् प्रियो भ्राता लक्ष्मणोऽनुजगामः स्नेहाद्विनयसम्पन्नः सुमित्रानन्दवर्धनः भ्रातरम् दयितो भ्रातुः सौभ्रात्रमनुदर्शयन् रामस्य दयिता भार्या नित्यम् प्राणसमाहिता जनकस्य कुले जाता देवमायेव निर्मिता सर्वलक्षणसम्पन्ना नारीणामुत्तमा वधूः सीताप्यनुगता रामम् शशिनम् रोहिणी यथा पौरैरनुगतो दूरम् पित्रा दशरथेन च शृङ्गवेरपुरे सूतम् गङ्गाकूले व्यसर्जयत् गुहमासाद्य धर्मात्मा निषादाधिपतिम् प्रियम् गुहेन सहितो रामो लक्ष्मणेन च सीतया तेवनेन वनम् गत्वा नदीस्तीर्त्वा बहूदकाः चित्रकूटमनुप्राप्य भरद्वाजस्य शासनात् रम्यमावसतम् कृत्वा रममाणा वने त्रयः देवगन्धर्वसङ्काशास्तत्र ते न्यवसन् सुखम् चित्रकूटम् गते रामे पुत्रशोकातुरस्तदा राजा दशरथः स्वर्गम् जगाम विलपन् सुतम् गते तु तस्मिन् भरतो वसिष्ठप्रमुखैर्द्विजैः नियुज्यमानो राज्याय नैच्छद्राज्यम् महाबलः स जगामवनम् वीरो रामपादप्रसादकः गत्वा तु स महात्मानम् रामम् सत्यपराक्रमम् अयाचद्भ्रातरम् राममार्यभावपुरस्कृतः
त्वमेव राजा धर्मज्ञ इति रामम् वचोऽब्रवीत् रामोऽपि परमोदारः सुमुखः सुमहायशाः न चैच्छत्पितुरादेशाद्राज्यम् रामो महाबलः पादुके चास्य राज्याय न्यासम् दत्त्वा पुनः पुनः निवर्तयामास ततो भरतम् भरताग्रजः सकाममनवाप्यैव रामपादावुपस्पृशन् नन्दिग्रामे करोद्राज्यम् रामागमनकाङ्क्षया गते तु भरते श्रीमान् सत्यसन्धो जितेन्द्रियः रामस्तु पुनरालक्ष्य नागरस्य जनस्य च तत्रागमनमेकाग्रो दण्डकान् प्रविवेशः प्रविश्यतु महारण्यम् रामो राजीवलोचनः विराधम् राक्षसम् हत्वा शरभङ्गम् ददर्शः सुतीक्ष्णम् चाप्यगस्त्यम् च अगस्त्यभ्रातरम् तथा अगस्त्यवचनाच्चैव जग्राहैन्द्रम् शरासनम् खड्गम् च परमप्रीतस्तूणी चाक्षयसायकौ वसतस्तस्य रामस्य वने वनचरैः सह ऋषयोऽभ्यागमन् सर्वे वधायासुररक्षसा स तेषाम् प्रतिशुश्राव राक्षसानाम् तदा वने प्रतिज्ञातश्च रामेण वधः संयति रक्षसाम् ऋषीणामग्निकल्पानाम् दण्डकारण्यवासिनाम् तेन तत्रैव वसता जनस्थाननिवासिनी विरूपिता शूर्पणखा राक्षसी कामरूपिणी ततः शूर्पणखा वाक्यादुद्युक्तान् सर्वराक्षसान् खरम् त्रिशिरसम् चैव दूषणम् चैव राक्षसम् निजघानरणे रामस्तेषाम् चैव पदानुगान् वने तस्मिन्निवसता जनस्थाननिवासिनाम् रक्षसान् निहतान्यासन् सहस्राणि 14 ततो ज्ञातिवधम् श्रुत्वा रावणः क्रोधमूर्च्छितः सहायम् वरयामास मारीचन्नाम राक्षसम् मार्यमाणः सुबहुशो मारीचेन स रावणः न विरोधो बलवता क्षमो रावण तेन ते अनादृत्य तु तद्वाक्यम् रावणः कालचोदितः जगामसः मारीचस्तस्याश्रमपदम् ददा तेन मायाविना दूरमपवाह्य नृपात्मजौ जहार भार्याम् रामस्य गृध्रम् हत्वा जटायुषम् गृध्रम् च निहतम् दृष्ट्वा हृताम् श्रुत्वा च मैथिली राघवः शोकसन्तप्तो विललापाकुलेन्द्रियः ततस्तेनैव शोकेन गृध्रम् दग्ध्वा जटायुषम् मार्गमाणो वने सीताम् राक्षसम् सन्ददर्शः कबन्धम् नाम रूपेण विकृतम् घोरदर्शनम् तन्निहत्य महाबाहुर्ददाह स्वर्गतश्च सः स चास्य कथयामास शबरीम् धर्मचारिणीम् श्रमणाम् धर्मनिपुणामभिगच्छेति राघव सोऽभ्यगच्छन्महातेजः शबरीम् शत्रुसूदनः शबर्या पूजितः सम्यग् ग्रामो दशरथात्मजः पम्पातीरे हनुमता सङ्गतो वानरेणः हनुमद्वचनाच्चैव सुग्रीवेण समागतः सुग्रीवाय च तत्सर्वम् शंसद्रामो महाबलः आदितस्तद्यथावृत्तम् सीतायाश्च विशेषतः सुग्रीवश्चापि तत्सर्वम् श्रुत्वा रामस्य वानरः चकारसख्यम् रामेण प्रीतश्चैवाग्निसाक्षिकम् ततो वानरराजेन वैरानुकथनम् प्रति रामायावेदितम् सर्वम् प्रणयाद् दुःखितेन च प्रतिज्ञातम् च रामेण तदा वालिवधम् प्रति वालिनश्च बलम् तत्र कथयामास वानरः सुग्रीवः शङ्कितश्चासीन् नित्यम् वीर्येण राघवे राघवप्रत्ययार्थम् तु दुन्दुभेः कायमुत्तमम् दर्शयामास सुग्रीवो महापर्वतसन्निभम् उत्स्मयित्वा महाबाहुः प्रेक्ष्य चास्ति महाबलः पादाङ्गुष्ठेन चिक्षेप सम्पूर्णम् 10 योजनम् बिभेद च पुनस्तालान् सप्तैकेन महेषुणा गिरिम् रसातलम् चैव जनयन् प्रत्ययम् तदा ततः प्रीतमनास्तेन विश्वस्तः स महाकपिः किष्किन्धाम् रामसहितो जगाम च गुहाम् तदा ततो गर्जद्धरिवरः सुग्रीवो हेमपिङ्गलः तेन नादेन महता निर्जगाम हरीश्वरः अनुमान्य तदा ताराम् सुग्रीवेण समागतः निजघान च तत्रैनम् शरेणैकेन राघवः ततः सुग्रीववचनात् धत्वा वालिनमाहवे सुग्रीवमेव तद्राज्ये राघवः प्रत्यपादयत् स च सर्वान् समानीय वानरान् वानर्षभः दिशः प्रस्थापयामास दिदृक्षुर्जनकात्मजा ततो गृध्रस्य वचनात् सम्पातेर्हनुमान् बली 100 योजन विस्तीर्णम् पुप्लुवे लवणार्णवम् तत्र लङ्काम् समासाद्य पुरीम् रावणपालिताम् ददर्श सीताम् ध्यायन्तीमशोकवनिकाम् गताम् निवेदयित्वाभिज्ञानम् प्रवृत्तिम् विनिवेद्य च समाश्वास्य च वैदेहीम् मर्दयामास तोरणम् 5 सेनाग्रगान् हत्वा 7 मन्त्रिसुतानपि शूरमक्षम् च निष्पिष्य ग्रहणम् समुपागमत् अस्त्रेणोन्मुक्तमात्मानम् ज्ञात्वा पैतामहाद्वरात् मर्शयन् राक्षसान् वीरो यन्त्रिणस्तान् यदृच्छया ततो दग्ध्वा पुरीम् लङ्कामृते सीताम् च मैथिलीम् रामाय प्रियमाख्यातुम् पुनरायान् महाकपिः सोऽभिगम्य महात्मानम् कृत्वा रामम् प्रदक्षिणम् न्यवेदयदमेयात्मा दृष्टा सीतेति तत्त्वतः ततः सुग्रीवसहितो गत्वा तीरम् महोदधेः समुद्रम् क्षोभयामास शरैरादित्यसन्निभैः दर्शयामास चात्मानम् समुद्रः सरिताम् पतिः समुद्रवचनाच्चैव नलम् सेतुमकारयत्
तेन गत्वा पुरीम् लङ्काम् हत्वा रावणमाहवे रामः सीतामनुप्राप्य पराम् व्रीडामुपागमत् तामुवाच ततो रामः परुषम् जनसंसदि अमृष्यमाणा सा सीता विवेशज्वलनम् सती ततोऽग्निवचनात् सीताम् ज्ञात्वा विगतकल्मषाम् कर्मणा तेन महता त्रैलोक्यम् सचराचरम् सदेव ऋषिगणम् तुष्टम् राघवस्य महात्मनः बभौ रामः सम्प्रहृष्टः पूजितः सर्वदैवतैः अभिषिच्य च लङ्कायाम् राक्षसेन्द्रम् विभीषणम् कृतकृत्यस्तदा रामो विद्वरः प्रममोदः देवताभ्यो वरम् प्राप्य समुत्थाप्य च वानरान् अयोध्याम् प्रस्थितो रामः पुष्पकेण सुहृद्वृतः भरद्वाजाश्रमम् गत्वा रामः सत्यपराक्रमः भरतस्यान्तिके रामो हनूमन्तम् व्यसर्जयत् पुनराख्यायिकाम् जल्पन् सुग्रीवसहितस्तदा पुष्पकम् तत्समारुह्य नन्दिग्रामम् ययौ तदा नन्दिग्रामे जटाम् हित्वा भ्रातृभिः सहितो नखः रामः सीतामनुप्राप्य राज्यम् पुनरवाप्तवान् प्रहृष्टमुदितो लोकस्तुष्टः पुष्टः सुधार्मिकः निरामयो ह्यरोगश्च दुर्भिक्षभयवर्जितः न पुत्रमरणम् केचित् द्रक्ष्यन्ति पुरुषाः क्वचित् नार्यश्चाविधवा नित्यम् भविष्यन्ति पतिव्रताः न चाग्निजम् भयम् किञ्चिन्नाप्सुमज्जन्ति जन्तवः न वातजम् भयम् किञ्चिन्नापि ज्वरकृतम् तथा न चापि क्षुद्भयम् तत्र न तस्करभयम् तथा नगराणि च राष्ट्राणि धनधान्ययुतानि च नित्यम् प्रमुदिताः सर्वे यथा कृतयुगे तथा अश्वमेधशतैरिष्ट्वा तथा बहुसुवर्णकैः गवाम् कोट्ययुतम् दत्त्वा विद्वद्भ्यो विधिपूर्वकम् असङ्ख्येयम् धनम् दत्त्वा ब्राह्मणेभ्यो महायशाः राजवंशान् शतगुणान् स्थापयिष्यति राघवः चातुर्वर्ण्यम् च लोकेऽस्मिन् स्वे स्वे धर्मे नियोक्ष्यति दशवर्षसहस्राणि दशवर्षशतानि च रामो राज्यमुपासित्वा ब्रह्मलोकम् प्रयास्यति इदम् पवित्रम् पापघ्नम् पुण्यम् वेदैश्च संवितम् यः पठेद्रामचरितम् सर्वपापैः प्रमुच्यते एतदाख्यानमायुष्यम् पठन् रामायणम् नरः सपुत्रपौत्रः सगणः प्रेत्य स्वर्गे महीयते पठन् द्विजो वा वृषभत्वमीयात् स्यात् क्षत्रियो भूमिपतित्वमीयात् वणिज्जनः पण्यफलत्वमीयात् जनश्च शूद्रोऽपि महत्त्वमीयात् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे प्रथमः सर्गः।